अथ द्वादश ज्योतिर्लिंगाणि सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनम् उज्जयिन्यां महाकालम् ओंकारं ममलेश्वरम् परल्यां वैजनाथं च डाकिन्यां भीमशङ्करम् सेतुवन्दे तु रामेशं नागेशं दारुकावणे वाराणस्यां तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं गृशनेशं शिवालये एतानि ज्योतिर्लिंगाणि सायं प्रातः पठे नरः सप्तजन्म कृतं पापं स्मरणेन विनश्यति सप्तजन्म कृतं पापं स्मरणेन विनश्यति इति द्वादश ज्योतिर्लिंगाणि।